Your spine straight. Close your eyes. Take a deep breath in and exhale. Take a deep breath in and exhale. Take a deep breath in. Hold it there. Oh, oh, ॐ गणानां त्वा गणपतिगं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आन शृण्वन्नोतिभिः सीदसादनम् ॐ श्रीमहागणपतये नमः। वर्णानामर्थसङ्घानां रसानां छन्दसामपि मङ्गलानां च कर्तारौ वन्दे वाणी विनायकौ भवानी शङ्करौ वन्दे श्रद्धा विश्वासरूपिणौ याभ्यां विना न पश्यन्ति सिद्धा स्वान्तस्थमीश्वरम् वन्दे बोधमयं नित्यं गुरुं शङ्कररूपिणम् यमाश्रितो हि वक्रोऽपि चन्द्रः सर्वत्र वन्द्यते नीलाम्बुजश्यामलकोमलाङ्गम् सीता समारोपितवामभागम् पाणौ महासायकचारुचापम् नमामि रामं रघुवंशनाथम् लालदेहलालीलसे अरुधरि लाल लंगूर वज्रदेह दानवदलन जय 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 कपिसूर यत्र यत्र रघुनाथ कीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् मनोजवं मारुततुल्यवेगम् जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। रामं रामानुजं सीतां भरतं भरतानुजं सुग्रीवं वायुसूनुं च प्रणमामि पुनः पुनः। नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यः नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहम् पारिजाततरुमूलवासिनं भावयामि पवमाननन्दनम् अञ्जनीनन्दनं वीरं जानकीशोकनाशनं कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करम् बुद्धिर्बलं यशो धैर्यं निर्भयत्वमरोगता अजाड्यं वाक्पटुत्वं च हनुमत्स्मरणात् भवेत्। ॐ आञ्जनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमत् प्रचोदयात् गोष्पदीकृतवाराशिं मशकीकृतराक्षसं रामायण महामाला रत्नं वन्दे नीलात्मजम् शान्तं शाश्वतमप्रमेयं मनघं निर्वाणशान्तिप्रदम् ब्रह्मा शम्भुफणीन्द्रसेव्यमनिशं वेदान्तवेद्यं विभुम् रामाख्यं जगदीश्वरं सुरगुरुं मायामनुष्यं हरिं वन्देऽहं करुणाकरं रघुवरं भूपालचूडामणिम् नान्या स्पृहा रघुपते हृदये स्मदीये सत्यं वदामि च भवानखिलान्तरात्मा भक्तिं प्रयच्छ रघुपुङ्गवनिर्भरां मे
कामादिदोषरहितं कुरु मानसं च अतुलितबलधामं हेमशैलाभदेहं धनुजवनकृशानं ज्ञानिनामग्रगण्यं सकलगुणनिधानं वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि वातजातं नमामि. Pranams to the Lord. Pranams to all the Mahatmas in tonight's Sundarkanam session. With His grace, we have completed first three sargas. Today, we'll enter the fourth sarga. Intention is to complete the fourth and also complete the fifth. So hopefully we can do it. And if anybody feels it very fast or not understanding any pronunciation, feel free to stop the class and ask your doubt. Because I'll not be saying any more the rules. Now all of us are very well versed in Alpa Prana, Mahaprana, Rasva, Dirgha, Anuswara rule, Visarga rule, and Dritva. But sometimes it may happen that it might slip our mind. And if you've not understood, feel free to ask. And if you feel uncomfortable to stop the session, just give me a personal message and I will deal with that in the later time. So feel free. The thing is, we are learning to chant Sundar Kanam. So the importance is on the pronunciation. So don't miss it. We are going with the flow, but feel free to stop at times. So those who want to volunteer, please raise hands. So seeing the number of hands, I can distribute the number of verses. Okay, Lavitama, first let's start with you. Chaturtha Sargaha. सनिर्जित्य पुरीं लङ्कां श्रेष्ठान्तां कामरूपिणीम् सनिर्जित्य पुरीं लङ्कां श्रेष्ठान्तां कामरूपिणीम् पुरीं लङ्काम् अनुस्वारा नकारा not nakara सनिर्जित्य पुरीं लङ्कां श्रेष्ठान्तां कामरूपिणीम् विक्रमेण महातेजा हनुमान् कपिसत्तमः विक्रमेण महातेजा हनुमान् कपिसत्तमः सनिर्जित्य पुरीं लङ्कां निःश्रेष्ठान्तां कामरूपिणीं विक्रमेण महातेजा हनुमान् कपिसत्तमः. Correct. सनिर्जित्य पुरीं लङ्कां श्रेष्ठान्तां कामरूपिणीं विक्रमेण महातेजा हनुमान् कपिसत्तमः अद्वारेण महावीर्यः प्राकारमवपुप्लुवे अद्वारेण महावीर्यः प्राकारमवपुप्लुवे निशिलङ्का महासत्त्वो विवेश कपिकुञ्जरः निशिलङ्कां महासत्त्वो विवेश कपिकुञ्जरः अद्वारेण महावीर्यः प्राकारमवपुप्लवे निशिलङ्कां महासत्त्वो विवेश कपिकुञ्जरः अद्वारेण महावीर्यः प्राकारमवपुप्लुवे निशिलङ्का महासत्त्वो विवेश कपिकुञ्जरः प्रविश्य नगरीं लङ्कां कपिराजहितङ्करः प्रविश्य नगरीं लङ्कां कपिराजहितङ्करः चक्रेथ पादं सव्यञ्च शत्रूणां सत्तुमूर्धनि चक्रेथ पादौ सव्यञ्च शत्रूणां सतुमूर्धनि प्रविश्य नगरीं लङ्कां कपिराजहितङ्करः चक्रेथ पादौ सव्यञ्च शत्रूणां सतुमूर्धनि आदौ वकारा प्रविश्य नगरीं लङ्कां कपिराजहितङ्करः चक्रेथ पादौ सव्यञ्च शत्रूणां सतुमूर्धनि प्रविष्टः सत्त्वसम्पन्नो निशायां मारुतात्मजः प्रविष्टः सत्त्वसम्पन्नो निशायां मारुतात्मजः स महापथमास्थाय मुक्तपुष्पविराजितम् समापथमास्थाय मुक्तपुष्पविराजितम्
प्रविष्टः सत्त्वसम्पन्नो निशायां मारुतात्मजः स महापथमास्थाय मुक्तपुष्पाविराजितम्। करेक्ट। प्रविष्टः सत्त्वसम्पन्नो निशायां मारुतात्मजः स महापथमास्थाय मुक्तपुष्पविराजितम् ततस्तु तां पुरीं लङ्कां रम्यामभिययौ कपिः। ततस्तु तां पुरीं लङ्कां रम्यामभिययौ कपिः। हसितोत्कृष्टनिनदैस्तूर्यघोषपुरस्कृतैः हसितोत्कृष्टनिनदैस्तूर्यघोषपुरस्कृतैः ततस्तु तां पुरीं लङ्कां रम्यामभिययौ कपिः। हसितोत्कृष्टनिनदैस्तूर्यघोषपुरस्कृतैः। Thank you, Dalita ma. No need to lower the hand because I'll take in the second round. So let the hand raise be there. ततस्तु तां पुरीं लङ्कां रम्यामभिययौ कपिः हसितोत्कृष्टनिनदैस्तूर्यघोषपुरस्कृतैः। Venkatesh ji. Next 5. वज्राङ्कुशनिकाशैश्च वज्रजालविभूषितैः वज्राङ्कुशनिकाशैश्च वज्रजालविभूषितैः गृहमेधैः पुरी रम्या बभासे द्यौरिवाम्बुदैः गृहमेधैः पुरी रम्या बभासे द्यौरिवाम्बुधैः निकाशैश्च वज्रजालविभूषितैः गृहमेधैः पुरीं रम्या बभासे द्यौरिवाम्बुदैः वज्राङ्कुशनिकाशैश्च वज्रजालविभूषितैः गृहमेधैः पुरी रम्या बभासे द्यौरिवाम्बुदैः प्रज्ज्वाल तदालङ्कारक्षो गणगृहैः शुभैः प्रज्वाल प्रज्ज्वाल प्रज्ज्वाल तदालङ्कारक्षो गणगुहैः शुभैः सीताभ्रसदृशैश्चित्रैः पद्मस्वस्तिकसंस्थितैः सदृशैश्चित्रैः पद्मस्वरितसंस्थितैः प्रज्ज्वाल तदालङ्कारक्षो गणगुहैः शुभैः सिताभ्रसदृशैश्चित्रैः पद्मस्वस्तिकसंस्थितैः प्रज्ज्वाल तदालङ्कारक्षो गणगृहैः शुभैः सिताभ्रसदृशैश्चित्रैः पद्मस्वस्तिकसंस्थितैः वर्धमानगृहैश्चापि सर्वतः सुविभूषितैः वर्धमानगृहैश्चापि सर्वतः सुविभूषितैः काञ्चित्रमाल्याभरणां कपिराजहितङ्करः कांश्चित्रमाल्याभरणां कपिराजहितङ्करः वर्धमानगृहैश्चापि सर्वतः सुविभूषितैः तां चित्रमाल्याभरणां कपिराजहितङ्करः ताञ्चित्र not तां not वकार ञकार वर्धमानगृहैश्चापि सर्वतः सुविभूषितैः ताञ्चित्रमाल्याभरणां कपिराजहितङ्करः राघवार्थे चरन् श्रीमान् ददर्श च ननन्द च
राघवार्थे चरं श्रीमान् ददर्श च ननन्द च भवनात् भवनं गच्छन् ददर्श कपिकुञ्जरः भवनाद् भवनं गच्छन् ददर्श कपिकुञ्जरः राघवार्थे चरं श्रीमान् ददर्श च ननन्द च भवनाद् भवनं गच्छन् ददर्श कपिकुञ्जरः राघवार्थे चरन् श्रीमान् ददर्श च ननन्द च भवनात् भवनं गच्छन् ददर्श कपिकुञ्जरः विविधाकृतिरूपाणि भवनानि ततस्ततः कृतिरूपाणि भवनानि ततस्ततः शुश्रावरुचिरङ्गीतं त्रिस्थानस्वरभूषितम् शुश्रावरुचिरङ्गीतं गीतं चित्रस्थानस्वरभूषितं Chitra is not विविध there. Three sthan. श्रीस्थान ओके शु ओके विविधाकृतिरूपाणि भवनानि ततस्ततः शुश्रावरुचिरङ्गीतं गीतं त्रिस्थानस्वरभूषितम् Thank you, Venkateshi. Vividhakriti bhavanani tatastatah Shushravarучirangītam Tristhānasvarabhūṣitam. Lalita Balasubramanian. Strīnām madana vidhānām divi chāpsarasāmiva. Lalita Balasubramanian. Am I Yes, ma'am. audible? Yes, I am. Now it is audible, ma'am. For me, Oh, I I think. was not. Okay, I have finished chanting that line. Okay. Sorry. Strīnām madana vidhānām divi chāpsarasāmiva. स्त्रीणां मदनविद्धानां दिवि चाप्सरसामिव शुश्रावकाञ्ची निनदन्नू पुराणाञ्च निस्वनम् शुश्रावकाञ्ची निनदन्नूपुराणां च निस्वनम् स्त्रीणां मदनविद्धानां दिवि चाप्सरसामिव शुश्रावकाञ्ची निनदन्नूपुराणां च निस्वनम् स्त्रीणां मदनविद्धानां दिवि चाप्सरसामिव शुश्रावकाञ्ची निनदन्नू पुराणाञ्च निस्वनम् सोपाननिनदांश्चापि भवनेषु महात्मनाम् सोपनानिनदांश्चापि भवनेषु सोपाननिनदांश्चापि भवनेषु महात्मनाम् आस्फोटितनिनादांश श्वेडितांश ततस्ततः आस्फोटितनिनादांश्च आस्फोटितनिनादांश्च क्ष्वेडिदांश ततस्ततः सोपाननिनदांश्चापि भवनेषु महात्मनाम् आस्फोटितनिनादांश्च क्ष्वेडिदांश्च ततस्ततः Second line, read again. आस्फोटितनिनादांश्च So asphotita, a ki matra is not there. Asphotita. आस्फोटितनिनादांश्च क्ष्वेडिदांश्च ततस्ततः Correct. सोपाननिनदांश्चापि भवनेषु महात्मनाम् आस्फोटितनिनादांश्च क्ष्वेडितांश्च ततस्ततः. So cha will have a dvitva. Asphotitaninádámsc kshveditámsc tatastataha chakshve. Because ksha itself is a conjunct. In that conjunct, there is another va is also added. So cha definitely will have one extra k sound of ksha. So asphotitaninádámsc chakshve. That one k of the ksha is going to come in cha. Chakshve.
आस्फोटितनिनादांश्चक्ष्वेडितांश्च ततस्ततः. Say with this one again. आस्फोटितदनिनादांश्च We are saying one extra the. Asphotita-ninadanscha. आस्फोटितनिनादांश्चक्ष्वेडिदांश ततस्ततः. Correct. शुश्रावजपतां तत्र मन्त्रान् रक्षो गृहेषु वै. शुश्रावजपतां तत्र मन्त्रान् रक्षो गृहेषु वै. स्वाध्यायनिरतांश्चैव यातु धानान् ददर्शसः. स्वाध्यायनिरतांश्चैव यातु धानान् ददर्शसः. शुश्रावजपतां तत्र मन्त्रान् रक्षो गृहेषु वै. स्वाध्यायनिरतांश्चैव यातु धानान् ददर्शसः. शुश्रावजपतां तत्र मन्त्रान् रक्षो गृहेषु वै. स्वाध्यायनिरतांश्चैव यातु धानान् ददर्शसः. रावणस्तव संयुक्तान् गर्जतो राक्षसानपि. रावणस्तव संयुक्तान् गर्जतो राक्षसानपि. राजमार्गं समावृत्य स्थितं रक्षो गणं महत्. राजमार्गं समावृत्य स्थितौ रक्षो गणं महत्. रावणस्तव संयुक्तान् गर्जतो राक्षसानपि. राजमार्गं समावृत्य स्थितौ रक्षो गणं महत्. स्थितौ. त is alpa prana, not sthitau. राजमार्गं समावृत्य स्थितौ रक्षो गणं महत्. Correct. रावणस्तव संयुक्तान् गर्जतो राक्षसानपि. राजमार्गं समावृत्य स्थितौ रक्षो गणं महत्. वृत्य स्थितौ. Tya will also have a pressure. Vru will also have a pressure because tya is a conjunct, stha is a conjunct. Rajamargam samavritya sthitam. It should be like that. ददर्श मध्यमे गुल्मे राक्षसस्य चरान् बहून्. ददर्श मध्यमे गुल्मे राक्षसस्य चरान् बहून्. Give me a minute, please. Hello. ഉണ്ട്. ഇപ്പൊ പുറത്തുണ്ടോ? Just give me a minute. There's a courier person who has called. I'll take the parcel and come because they will need the food. I'm so sorry for this.
Hello, am I audible? I'm so sorry for this. There's no other way. Okay, so let's start from that 15. ददर्श मध्यमे गुल्मे राक्षसस्य चरान् बहून् ददर्श मध्यमे गुल्मे राक्षसस्य चरान् बहून् दीक्षितान् जटिलान् मुण्डान् गोजिनाम्बरवाससः दीक्षितान् जटिलान् मुण्डान् को गोजिनाम्बरवाससः तदर्श मध्यमे गुल्मे राक्षसस्य चरान् बहून् दीक्षितान् जटिलान् मुण्डान् गोजिनाम्बरवाससः. Thank you, Lalitama. ददर्श मध्यमे गुल्मे राक्षसस्य चरान् बहून् दीक्षितान् जटिलान् मुण्डान् गोजिनाम्बरवाससः. निखिलाजी, next 5. दर्भमुष्टिप्रहरणान् अग्निकुण्डायुधांस्तथा दर्भमुष्टिप्रहरणानग्निकुण्डायुधांस्तथा कूटमुद्गरपाणींश्च दण्डायुधधरानपि कूटमुद्गरपाणिंश्च दण्डायुधधराणपि दर्भमुष्टिप्रहरणानग्निकुण्डायुधांस्तथा कूटमुद्गरपाणिंश्च दण्डायुधधरानपि दर्भमुष्टिप्रहरणान् अग्निकुण्डायुधांस्तथा कूटमुद्गरपाणींश्च दण्डायुधधरानपि एकाक्षेणेकवर्णांश्च लम्बोदरपयोधरान् एकाक्षानेकवर्णांश्च लम्बोदरपयोधरान् करालान् भुग्नवक्त्रांश्च विकटान् वामनांस्तथा करालान् भुग्नवक्त्रांश्च विकटान् वामनांस्तथा एकाक्षानेकवर्णांश्च लम्बोदरपयोधरान् करालान् भुग्नवक्त्रांश्च विकटान् वामनांस्तथा एकाक्षानेकवर्णांश्च लम्बोदरपयोधरान् करालान् भुग्नवक्त्रांश्च विकटान् वामनांस्तथा. So the common mistake is to say lambodhara. It's not lambodhara, lambodara and payodhara. And then you'll say payodhara. So there the and the should not be interchanged. Lamba udara. So meaning is different. Udara. Can't say lambodhara. Just mark over there. धन्विनः खड्गिनश्चैव शतघ्नीमुसलायुधान् धन्विनः खड्गिनश्चैव शतघ्नीमुसलायुधान् परिघोत्तमहस्तांश विचित्रकवचोज्ज्वलान् परिघोत्तमहातांश्च महस्तांश्च परिघोत्तमहस्तांश्च विचित्रकवचोज्ज्वलान् धन्विनः खड्गिनश्चैव शतघ्नीमुसलायुधान् परिघोत्तमहस्तांश्च विचित्रकवचोज्ज्वलान् धन्विनः खड्गिनश्चैव शतघ्नीमुसलायुधान् परिघोत्तमहस्तांश्च विचित्रकवचोज्ज्वलान् परिघोत्तमहस्तांश्च नातिस्थूलान्. Do you feel, you get the feel of we are doing like Durga Saptashati because the way the war is happening. Even last time I wanted to comment, but today like it's going on the same thing like that. Nati sthulan, nati krushan, nati dirghati hrasvakan. नाति स्थूलान् नाति कृशान् नाति दीर्घाति ह्रस्वकान्. Dirghati, the alpa prana. Which one, Varshaji? Nati dirghati. Okay. नाति स्थूलान् नाति कृशान् नाति
नाति दीर्घा ह्रस्वकान् Nati dirghati hrasvaka. नाति दीर्घाति ह्रस्वकान् Stula is fat, Krusha is thin, Dirgha is long, Hrasva is short. So nati, not too fat, not too short, not too long, not too short. Thin, sorry, not too fat and thin. Stula and Krusha, Dirgha and Hrasva, na ati. So that's how it is rhyming over there. Nati Gauran, so not too fair, not too black, Nati Krishna, Nati Kubjan, not too dwarf, na Vamanan, and not even shorter than that. Nati Gauran, Nati Krishnan, Nati Kubjan, na Vamanan. नाति गौरान् नाति कृष्णान् नाति कुब्जान् न वामनान् नाति स्थूलान् नाति कृशान् नाति दीर्घाति ह्रस्वकान् नाति गौरान् नाति कृष्णान् नाति कुब्जान् न वामनान् Nati Sthulan, Nati Krishan, Nati Dirghati Hrasvakan, Nati Gauran, Nati Krishnan, Nati Kubjan Navamanan, Virupan Bahurupansha Surupansha Suvarchasaha. विरूपान् बहुरूपांश्च स्वरूपांश्च सुवर्चसः Bhajinah Patika, Dhvajinah Patakinashchaiv Dadarsh Vividhayudhan. ध्वजिनः पताकिनश्चैव ददर्श विविधायुधान् विरूपान् बहुरूपांश्च स्वरूपांश्च सुवर्चसः ध्वजिनः पताकिनश्चैव ददर्श विविधायुधान् Virupan Bahurupanscha Surupanscha Suvarchasaha Dhvajinah Patakinashchaiva Dadarsha Vividhayudhan. Thank you, Nikhila ji. Radha Krishnan ji. Next 5. Shakti Vrikshayudhamschaiva Pattishashanidharinaha. शक्तिवृक्षायुधांश्चैव पट्टिशासनिधारिणः क्षेपणीपाशहस्तांश ददर्श स महाकपिः क्षेपणीपाशहस्तांश्च ददर्श स महाकपिः शक्तिवृक्षायुधांश्चैव पट्टिशासनिधारिणः क्षेपणीपाशहस्तांश्च ददर्श स महाकपिः शक्तिवृक्षायुधांश्चैव पट्टिशासनिधारिणः क्षेपणीपाशहस्तांश ददर्श स महाकपिः स्रग्विणस्त्वनुलिप्तांश्च वराभरणभूषितान् स्रग्विणस्त्वनुलिप्तांश्च वराभरणभूषितान् वेरी गुड नानावेशसमायुक्तान् यथा स्वैरचरान् बहून् नानावेशसमायुक्तान् यथा स्वैरचरान् बहून् स्रग्विणस्त्वनुलिप्तांश्च वराभरणभूषितान् नानावेशसमायुक्तान् यथा स्वैरचरान् बहून् स्रग्विणस्त्वनुलिप्तांश्च वराभरणभूषितान् नानावेशसमायुक्तान् यथा स्वैरचरान् बहून् तीक्ष्णशूलधरांश्चैव वज्रिणश्च महाबलान् तीक्ष्णशूलधरांश्चैव वज्रिणश्च महाबलान् नास्ति दीर्घ शतसाहस्रमव्यग्रमारक्षं मध्यमं कपिः शतसाहस्रमव्यग्रमारक्षं मध्यमं कपिः तीक्ष्णशूलधरांश्चैव तीक्ष्ण से तीक्ष्ण तीक्ष्णशूलधरांश्चैव वज्रिणश्च महाबलान् शतसाहस्रमव्यग्रमारक्षं मध्यमं कपिः तीक्ष्णशूल so तीक्ष्णस्ति shulashu so we'll have to hold one extra matra to get that dirgha not to say तीक्ष्ण so one
Then Shula, that Shu. Tikshna Shooladharamश्चैव वज्रिणश्च महाबलान् शतसाहस्रमव्यग्रमारक्षं मध्यमं कपिः रक्षोऽधिपतिनिर्दिष्टं ददर्शान्तः पुराग्रतः रक्षोऽधिपतिनिर्दिष्टं ददर्शन्तः पुराग्रतः ददर्शान्त आकी मात्रा ददर्शान्तः पुराग्रतः स तदा तद्गृहं दृष्ट्वा महाहाटकतोरणम् स तदा तद्गृहं दृष्ट्वा महाहाटकतोरणम् रक्षोऽधिपतिनिर्दिष्टं ददर्शान्तः पुराग्रतः स तदा तद्गृहं दृष्ट्वा महाहाटकतोरणम् रक्षोऽधिपतिनिर्दिष्टं ददर्शान्तः पुराग्रतः स तदा तद्गृहं दृष्ट्वा महाहाटकतोरणम् राक्षसेन्द्रस्य विख्यातमद्रिमूर्धि प्रतिष्ठितं मूर्धि प्रतिष्ठितम् राक्षसेन्द्रस्य विख्यातमद्रिमूर्ध्नि प्रतिष्ठितम् The Murdni's Ni is a conjunct, but Mu is a Dirgha. So Mu is not getting a Dvitva sound. But Pratishtitam Pra is a conjunct, but Ni is a Rasva. So that Ni is getting a Dvitva sound. Murdni Pratishtitam. So Hasva sounds are getting Dvitvas. Okay. Pundarikavatam sabhih parikhabhih samavritam. पुण्डरीकावधंसाभिः परिखाभिः समावृतम् राक्षसेन्द्रस्य विख्यातमद्रिमूर्ध्नि प्रतिष्ठितम् पुण्डरीकावधंसाभिः परिखाभिः समावृतम् Thank you, Radhakrishnan-ji. राक्षसेन्द्रस्य विख्यातमद्रिमूर्ध्नि प्रतिष्ठितं पुण्डरीकावतंसाभिः परिखाभिः समावृतम्. गायत्री मा. Next 5. प्राकारवृत्तमत्यन्तं ददर्श समहाकपिः. प्राकारवृतमत्यन्तं ददर्श समहाकपिः त्रिविष्टपनिभं दिव्यं दिव्यनादविनादितम्. द्रिविष्टपनिभं दिव्यं त्रिविष्टपनिभं दिव्यं दिव्यनादविनादितम् प्राकारवृत्तमत्यन्तं ददर्श समहाकपिः त्रिविष्टपनिभं दिव्यं दिव्यनादविनादितम्. We should not say Mahakapihi, cannot happen. Mahakapihi, have to cut it short. Rasva sound. Prakaravritam dadarsha samahakapihi Trivishtapanibhan divyan divyanada vinaditam Vajifreshita sanghushtan naditam bhushanaistatha. वाजिक्रेशितसङ्कुष्टन् नादितं भूषणैस्तथा रथैर्यानैर्विमानैश्च तथा हयगजैः शुभैः रथैर्यानैर्विमानैश्च तथा हयगजैः शुभैः वाजिह्येषितसङ्गुष्टं नादितं भूषणैस्तथा रथैर्यानैर्विमानैश्च तथा हयगजैः शुभैः. Shubhaihi, not Shubhai. Ha, Mahaprana has to be there. Vajihresita sanghushtan naditam bhushanaistatha Rathairyanair vimanaischa tatha hayagajai shubhaihi. That Dvitva we should not forget. Vajirhreshita jihhreshita. Okay. Varanaischa chaturdantai shvetabhranichayopamaihi. वारणैश्च चतुर्दन्थैर्
श्वेताभ्रनिचयोपमैः Antaish visarga shakara, there is no rekha over there. Bhushitairuchiradvaram mattaish mrugapakshibhihi. भूषितैरुचि रद्वारं मत्तैश्च मृगपक्षिभिः वारिणैश्च Not bihi. Bihi mahaprana, let the force of the prana be there. मृगपक्षिभिः Hmm. वारणैश्च चतुर्दन्थैः Shvetabhra. श्वेताभ्रनिचयोपमैः भूषितैरुचिरद्वारं मत्तैश्च मृगपक्षिभिः Rushitai's bha mahapranah. Varanaishcha chaturdantai shvetabhranichayopamaihi. Bhushitairuchiradvaram mattaischa mrugapakshibhihi. Rakshitam sumahaviryairyatu dhanai sahasrashaha. रक्षितं वीर्यै यातु धानै सहस्रशः राक्षसाधिपतेर्गुप्तमाविवेश गृहं कपिः राक्षसाधिपतेर्गुप्तमाविवेश गृहं कपिः रक्षितं सुमहावीर्यै यातु धानैः सहस्रशः राक्षसाधिपतेर्गुप्तमाविवेश गृहं कपिः रक्षितं सुमहावीर्यैर्यातु धानैः सहस्रशः राक्षसाधिपतेर्गुप्तमाविवेश गृहं कपिः साहेमजाम्बूनदश्चक्रवालम् महार्घमुक्तामणिभूषितान्तम् परार्घकाला गुरुचन्दनार्हम् परार्घ्यकालाल गुरुचन्दनार्हम् Kalala is not the Kala Guru. काला गुरुचन्दनार्हम् Saravanantah Puramavivesh. तरावणान्तःपुरमाविवेश Om Tat Sat ॐ तत्सत् Ityarshe Srimad Ramayane इत्याशे श्रीमद् रामायणे Valmiki Adi Kavye वाल्मीकिगे आदिकाव्ये Sundara Kande Chaturtha Sargaha Hari Om Tat Sat सुन्दरकाण्डे चतुर्थः सर्गः हरि ओम् तत्सत् सहेमजाम्बूनदचक्रवालम् महार्घमुक्तामणिभूषितान्तम् परार्घ्यकाला गुरुचन्दनार्हम् सरावणान्तःपुरमाविवेश ॐ तत्सत् इत्यार्थे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये सुन्दरकाण्डे चतुर्थः सर्गः हरि ओम् तत्सत् सहेमजाम्बूनदचक्रवालम् महार्घमुक्तामणिभूषितान्तम् परार्घ्यकाला गुरुचन्दनार्हम् सरावणान्तः पुरमाविवेश ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे वाल्मीकिः आदिकाव्ये सुन्दरकाण्डे चतुर्थः सर्गः हरि ओम् तत्सत् Shri Sita Ramachandrarpanamastu. With his immense krupa, we have completed this. We are going to go for the Panchamaskandha. Sharanya, you will start with it. Somebody in daily Gita borrow 15 minutes and keep. So you could start at 7 o'clock. Because only one chapter, second chapter has to be done instead of 6:45.
So please put a message in Daily Gita that it would be 15 minutes later. We'll try to complete this chapter today. Let's start the fifth sarga. Panchama sarga. Tata samadhya Sharanyah. Tata samadhyangatamam shumantam. ततस्य मध्यं गतमंशुमन्तम् Jyotsnavitanam muhurudvamantam. ज्योत्स्नाभितानं मुहूर्ध्वमन्तम् तदर्श धीमान् भुवि भानुमन्तम्. तदर्श धीमान् भुवि भानुमन्तम् गोष्ठे वृषं मत्तमिव भ्रमन्तम्. गोष्ठे वृषन्मत्तमिव भ्रमन्तम् ततस्य मध्यं गतमंशुमन्तम् ज्योत्स्नाभितान् मुहुरुद्वमन्तम् ददर्श धीमान् भुवि भानुमन्तम् गोष्ठे वृषन्मत्तमिव भ्रमन्तम्. Very good. We'll go a little higher pitch, it will sound better. Tata samadhyangatamam shumantam jyotsnavitanam muhurudvamantam dadarsha dhiman bhuvi bhanumantam gošthe vrusham mattamiva bhramantam lokasya papani vinashayantam. लोकस्य पापानि विनाशयन्तम् महोदधिञ्चापि समेधयन्तम्. महोदधिञ्चापि समेधयन्तम् भूतानि सर्वाणि विराजयन्तम्. भूतानि सर्वाणि विराजयन्तम् ददर्श शीतांशुमथाभियान्तम्. तदर्श शीतांशुमथाभियान्तम् लोकस्य पापानि विनाशयन्तम् महोदधिञ्चापि समेधयन्तम् भूतानि सर्वाणि विराजयन्तम् ददर्श शीतांशुमथाभियान्तम्. Very good. लोकस्य पापानि विनाशयन्तम् महोदधिञ्चापि समेधयन्तम् भूतानि सर्वाणि विराजयन्तम् ददर्श शीतांशुमथाभियान्तम् या भाति लक्ष्मीर्भुवि मन्दरस्था. या भाति लक्ष्मीर्भुवि मन्दरस्था. Those who have switched off the camera, I will lower their hands because it's blank screen over there. Yatha pradosheshu cha we'll start again. Ya bhati lakshmirbhuvi mandarastha. या भाति लक्ष्मीर्भुवि मन्दरस्था यथा प्रदोषेषु च सागरस्था. यथा प्रदोषेषु च सागरस्था तथैव तोयेषु च पुष्करस्था. तथैव तोयेषु च पुष्करस्था राजसाचारुनिशाकरस्था. राजसा चारुनिशाकरस्था या भाति लक्ष्मीर्भुवि मन्दरस्था यथा प्रदोषेषु च सागरस्था तथैव तेषु च पुष्करस्था राजसा चारुनिशाकरस्था. या भाति लक्ष्मीर्भुवि मन्दरस्था यथा प्रदोषेषु च सागरस्था तथैव तोयेषु च पुष्करस्था राजसाचारुनिशाकरस्था. So all the Mahaprana, the tha landing should be good, otherwise it will be problem. It won't sound nice also and meaning will also change.
हंसो यथा राजतपञ्जरस्थः हंसो यथा राजतपञ्जरस्थः सिंहो यथा मन्दरकन्दरस्थः सिंहो यथा मन्दरकन्दरस्थः वीरो यथा गर्वितकुञ्जरस्थः वीरो यथा गर्वितकुञ्जरस्थः चन्द्रोऽपि बभ्राज तथाम्बरस्थः चन्द्रोऽपि बभ्राज तथाम्बरस्थः हंसो यथा राजतपञ्जरस्थः सिंहो यथा मन्दरकन्दरस्थः वीरो यथा गर्वितकुञ्जरस्थः चन्द्रोऽपि बभ्राज तथाम्बरस्थः हंसो यथा राजतपञ्जरस्थः सिंहो यथा मन्दरकन्दरस्थः वीरो यथा गर्वितकुञ्जरस्थः चन्द्रोऽपि बभ्राज तथाम्बरस्थः स्थितः ककुद्मानिव तीक्ष्णशृङ्गः स्थितः ककुन् Auntie, can you repeat it? या ककुद्मानिव स्थितः ककुद्मानिव तीक्ष्णशृङ्गः स्थितः ककुद्मानिव तीक्ष्णशृङ्गः महाचलश्वेत इवोर्ध्वशृङ्गः महाचलश्वेत इवोर्ध्वशृङ्गः करेक्ट हस्तीव जाम्बूनदबद्धशृङ्गः हस्तीव जाम्बूनदबद्धशृङ्गः महाचलश्वेत इवोर्ध्वशृङ्गः Auntie, I have Vibhati Chandra. sorry yes विभाति चन्द्रः परिपूर्णशृङ्गः भाति चन्द्रः परिपूर्णशृङ्गः स्थितः ककुद्मानिव तीक्ष्णशृङ्गः महाचलश्वेत इवोर्ध्वशृङ्गः हस्तीव जाम्बूनदबद्धशृङ्गः विभाति चन्द्रः परिपूर्णशृङ्गः स्थितः ककुद्मानिव तीक्ष्णशृङ्गः महाचलश्वेत इवोर्ध्वशृङ्गः हस्तीव जाम्बूनदबद्धशृङ्गः विभाति चन्द्रः परिपूर्णशृङ्गः Sharanya, you are not tired, then you can do your second round 5 verses now, or you want to rest and then come back for 5. You can do next 5? Auntie. Good. Then let's do it. विनष्टशीताम्बुतुषारपङ्कः विनष्टशीताम्बुतुषारपङ्कः महाग्रहग्राहविनष्टपङ्कः महाग्रहग्राहविनष्टपङ्कः प्रकाशलक्ष्म्याश्रयनिर्मलाङ्कः प्रकाशलक्ष्म्याश्रयनिर्मलङ्कः रराजचन्द्रो भगवान् शशाङ्कः राजचन्द्रो भगवान् शशाङ्कः भगवान् did you say भगवान् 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 विनष्टशीताम्बुतुषारपङ्कः महाग्रहग्राहविनष्टपङ्कः प्रकाशलक्ष्म्याश्रयनिर्मलाङ्कः राजचन्द्रो भगवान् शशाङ्कः
Very good. So we have to enjoy this Sanskrit actually. The words he has made to rhyme, it's a very beautiful construction. Vinashta Shitambu Tushara Pankaha Mahagrahagraha Vinashta Pankaha Prakasha Lakshmyashriya Nirmalankaha Raraja Chandro Bhagavan Shashankaha Shilatalam Prapya Yatha Mrigendraha. शिलातलं प्राप्य यथा मृगेन्द्रः महारणं प्राप्य यथा गजेन्द्रः महारणं प्राप्य यथा गजेन्द्रः राज्यं समासाद्य यथा नरेन्द्रः राज्यं समासाद्य यथा नरेन्द्रः तथा प्रकाशो विरराजचन्द्रः तथा प्रकाशो विरराजचन्द्रः शीलातलं प्राप्य यथा मृगेन्द्रः महारणं प्राप्य यथा गजेन्द्रः राज्यं समासाद्य यथा नरेन्द्रः तथा प्रकाशो विरराजचन्द्रः. Good. शिलातलं प्राप्य यथा मृगेन्द्रः महारणं प्राप्य यथा गजेन्द्रः राज्यं समासाद्य यथा नरेन्द्रः तथा प्रकाशो विरराजचन्द्रः प्रकाशचन्द्रोदय नष्टदोषः प्रकाशचन्द्रोदय नष्टदोषः प्रवृद्धरक्षः पिशिताशदोषः प्रवृद्धरक्षः पिशिताशदोषः रामाभिरामेरितचित्तदोषः रामाभिरामेरितचित्तदोषः स्वर्गप्रकाशो भगवान् प्रदोषः स्वर्गप्रकाशो भगवान् प्रदोषः प्रकाशचन्द्रोदय नष्टदोषः प्रवृद्धरक्षः पिशीता सदोषः रामाभिरामेरितचित्तदोषः स्वर्गप्रकाशो भगवान् प्रदोषः. So when in that first two lines, when the sh is coming, the murdhani sh should invariably sound murdhani to show the difference. Prakasha, nashta, dosha. See? Pishitasha, dosha. So the sh and the murdhani sh, we should definitely sound different. Then the chanting sounds better. And also for the Shuddha of grammar wise also. Prakasha Chandrodaya Nashta Doshaha Pravruddharakshah Pishitasha Doshaha Ramabhiramerita Chitta Doshaha Swarga Prakasho Bhagavan Pradoshaha Tantri Swarah Karna Sukhah Pravrittaha तन्त्रीश्वराः कर्णसुखाः प्रवृत्ताः स्वपन्ति नार्यः पतिभिः सुवृत्ताः स्वपन्ति नार्यः पतिभिः सुवृत्ताः नक्तञ्चराश्चापि तथा प्रवृत्ता नक्तञ्चराश्चापि तथा प्रवृत्ता विहर्तुमत्यद्भुतरौद्रवृत्ताः The word is vihartu atyadbhuta. Ati adbhuta. Vihartumatyadbhuta.
विहर्तुम् अत्यद्भुत रौद्रवृत्ताः तन्त्रीस्वराः Because the three you have to hold dirgha, then it will fit in the di. Tantri swarah karana. तन्त्रीस्वराः कर्णसुखाः प्रवृत्ताः स्वपन्ति नार्यः पतिभिः सुवृत्ताः नक्तञ्चराश्चपि तथा प्रवृत्ता विहर्तुमत्यद्भुतरौद्रवृत्ताः. Next time, charashcha. One ati matra was missed. It's good. Tantri swarah karana sukha pravrittaha swapanti naryah patibhih suvrittaha naktancharaschaapi tatha pravritta vihartumatyadbhuta raudravrittaha vihartumatya. Matya, the tears ma will have a pressure because of dvitva. Adbhuta, the tya will have a pressure because the and bhu are there. Vihartu matyadbhuta, matyadbhuta, like that sound has to come. Okay, next. Last one for you, Shranya. Matta pramattani samakulani. Matta pramattani samakulani. Rathashva bhadrasana sankulani. रथाश्वभद्रासन संकुलानि वीरश्रिया चापि समाकुलानि ददर्श धीमान् सकपिः कुलानि मत्तप्रमत्तानि समाकुलानि रथाश्वभद्रासन संकुलानि वीरश्रिया चापि समाकुलानि ददर्श धीमान् सकपिः कुलानि. Thank you, Sharanya. Such a joy to have you, Chan. Thank you. And lovely stamina you held to, because for such bigger verses, you need stamina, concentration. You did so well. Thank you. Thank you, Auntie. Matta pramattani samakulani. Ma will have a pressure. Ta is a conjunct. Ta will have a pressure. Pra is a conjunct. And again, ma will have a pressure because next tani is ta is a conjunct. Matta pramattani. So, matta pramattani. So, there are three consecutive conjuncts coming. We have to hold that sound. Matta pramattani samakulani rathashva bhadrasana sankulani. Bhas mahaprana and also conjunct. Also dvitva, that's why. Veerashriya, Rashriya. Shra is a conjunct, Ra will have a pressure. Veerashriya chapi samakulani dadarsha dhiman sakapih kulani. Okay. Lalita Balasubramanyam ji. Next 5. Parasparanchadhikamakshipanti. Parasparanchadhikamakshipanti. Bhujansha peenanadhivikshipanti. Bhujansha peenanadhivikshipanti. Vikshipanti. Bhujansha peenanadhivikshipanti. Matta pralapanadhivikshipanti. Matta pralapanadhivikshipanti. Mattani chanonyamadikshipanti. Mattani chanyonyamadhikshipanti. Parasparanchadhikamakshipanti. Bhujansha Parasparanchadhikamakshipanti. Bhujansha peenanadhivikshipanti. Matta pralapanadhivikshipanti. Mattani chanyonyamadhikshipanti.
परस्परं चाधिकमाक्षिपन्ति आक्षिपन्ति माक्षिपन्ति no dritva sound but next bhujansha peenanadhi vikshipanti vikshipanti makshipanti kshipanti is the word but when a swara is a dirgha makshipanti v is a rasva swara vikshipanti so v is having a pressure so in the chanting we will have to have those modulations परस्परं चाधिकमाक्षिपन्ति भुजांश पीनानधिविक्षिपन्ति मत्तप्रलापानधिविक्षिपन्ति मत्तानि चान्योन्यमधिक्षिपन्ति so all the dritvas we should get right it sounds good the chanting becomes powerful and also the shuddhata of the chanting means the power of the mantra aspect next रूपाणि चित्राणि च विक्षिपन्ति sorry रक्षांसि वक्षांसि च विक्षिपन्ति रक्षांसि वक्षांसि च विक्षिपन्ति गात्राणि कान्तासु च विक्षिपन्ति गात्राणि कान्तासु च विक्षिपन्ति रूपाणि चित्राणि च विक्षिपन्ति रूपाणि चित्राणि च विक्षिपन्ति दृढानि चापानि च विक्षिपन्ति दृढानि चापानि च विक्षिपन्ति रक्षांसि वक्षांसि च विक्षिपन्ति गात्राणि कान्तासु च विक्षिपन्ति रूपाणि चित्राणि च विक्षिपन्ति दृढानि चापानि च विक्षिपन्ति very good रूपाणि that is anakara but drudhani chapani that is nakara so where the murdhani ina goes we have to make it na sound because there is a dental na also coming so na again that clarity in the speech has to be there rakshamsi vakshamsi cha vikship vakshamsi va is also dvitva because ksha is conjunct ka and ksha together is conjunct ksha so vakshamsi vak that va will have pressure and ka will come rakshamsi ra is also a dvitva sound रक्षांसि वक्षांसि च विक्षिपन्ति गात्राणि कान्तासु च विक्षिपन्ति रूपाणि चित्राणि च विक्षिपन्ति दृढानि चापानि च विक्षिपन्ति ददर्श कान्ताश्च समालभन्त्यः ददर्श कान्ताश्च समालभन्त्यः तथा परास्तत्र पुनः स्वपन्त्यः तथा परास्तत्र पुनः स्वपन्त्यः because we said samalabhantyah visarga has there so we shouldn't start with tatha sa is gone as a visarga we have to start with tatha parastatra surupavaktrasya tatha hasantyah सुरूपवक्त्राश्च तथा हसन्त्यः क्रुद्धाः पराश्चापि विनिश्वसन्त्यः क्रुद्धाः पराश्चापि विनिश्वसन्त्यः तदर्श कान्ताश्च समालभन्त्यः तथा परास्तत्र पुनः स्वपन्त्यः सुरूपवक्त्राश्च तथा हसन्त्यः क्रुद्धाः पराश्चापि विनिश्वसन्त्यः ददर्श कान्ताश्च समालभन्त्यः तथा परास्तत्र पुनः स्वपन्त्यः सुरूपवक्त्राश्च तथा हसन्त्यः क्रुद्धाः पराश्चापि विनिश्वसन्त्यः महागजैश्चापि तथा नदद्भिः महागजैश्चापि तथा नदद्भिः सुपूजितैश्चापि तथा सुसद्भिः सुपूजितैश्चापि तथा सुसद्भिः रराजवीरैश्च विनिश्वसद्भिः रराजवीरैश्च विनिश्वसद्भिः हृदा भुजङ्गैरिव निश्वसद्भिः हृदा भुजङ्गैरिव निश्वसद्भिः महागजैश्चापि तथा नदद्भिः सुपूजितैश्चापि तथा सुसद्भिः रराजवीरैश्च विनिश्वसद्भिः हृदा भुजङ्गैरिव निश्वसद्भिः
महागजैश्चापि तथा नदद्भिः सुपूजितैश्चापि तथा सुसद्भिः. So this bhihi mahaprana has to come. Many will say bihi, not bihi, bhihi. And also it is a rasva sound. So all endings has to be sharp and crisp. To fit the tune, cannot say nadadhihi, cannot go like that. Nadadhihi, you have to cut the sound and retain all the endings rasva. महागजैश्चापि तथा नदद्भिः सुपूजितैश्चापि तथा सुसद्भिः रराजवीरैश्च विनिश्वसद्भिः ह्रदा भुजङ्गैरिव निश्वसद्भिः. So we should maintain our power of prana to get the mahaprana and also control over the prana to end it rasva. It cannot go out of control. Buddhi pradhanam ruchirabhidhanam. बुद्धि प्रधानान् रुचिराभिधानान्. So all mahaprana is coming. Buddhi, dha mahaprana, and also dvitva, dha mahaprana, ruchira, bhi, bha mahaprana, dha. So there is lot of power and control now on the tongue. We need concentration, and dvitva also has to come. Buddhi pradhanam ruchira abhidhanam. बुद्धि प्रधानान् रुचिराभिधानान्. Has mahaprana? बुद्धि प्रधानान् रुचिराभिधानान्. संश्रद्दधानां जगतः प्रधानां. संश्रद्दधानां जगतः प्रधानान्. So now samshraddha over there, that the is alpa prana, and the next word is that dha. So sometimes what happens in anticipation, we'll make this shraddhas the also mahaprana. That should not be there. So again, control of the prana should be there. Samshraddha dha. The next word is only mahaprana. So we should not execute our mahaprana on this the. So bring the mind. संश्रद्दधानां जगतः प्रधानां. संश्रद्दधानां जगतः प्रधानान्. Very good. नानाविधानां रुचिराभिधानां. नानाविधानान् रुचिराभिधानान्. तदर्श तस्यां पुरीयातु धानां. तदर्श तस्यां पुरीयातु धानान्. बुद्धि प्रधानान् रुचिराभिधानान्. संश्रद्दधानां जगतः प्रधानान्. नानाविधानान् रुचिराभिधानान्. तदर्श तस्यां पुरीयातु धानान्. Wow, complete justice done, Lalita. Thank you. So if we do that, really we will also feel happy of chanting, and also the sound becomes perfect. Buddhi pradhanan ruchirabhidhanan samshraddadhanan jagatah pradhanan nana vidhanan ruchirabhidhanan dadarsha tasyam puriyatu dhanan. Lalita Rachoriji. Next 5. Nananda drishtva sachataan surupan. ननन्द दृष्ट्वा सचतान् सुरूपान्. Nana gunanatma gunanurupan. नानागुणानात्मगुणानुरूपान्. Vidyotamanan sachatan surupan. विद्योत्तमानान् सचतान् सुरूपान्. Tadarshakaंश्चिच्च punarvirupan. ददर्श कांश्चिच्च पुनर्विरूपान्. ननन्द दृष्ट्वा, is this दृष्ट्वा? Yes, correct. ननन्द दृष्ट्वा सचतान् सुरूपान्. नानागुणानात्मगुणानुरूपान्. विद्योतमानान् सचतान् सुरूपान्. ददर्श कांश्चिच्च पुनर्विरूपान्. Nananda drishtva sachatan surupan nana gunanatma gunanurupan vidyotamanan sachatan surupan dadarsha kaंश्चिच्च punarvirupan tato vararhasu vishuddha bhavaha. ततो वरार्हः सुविशुद्धभावाः.
तेषां स्त्रियस्तत्र महानुभावाः तेषां स्त्रियस्तत्र Sir has gone. महानुभावाः. Bhavaha visarga, sir has gone. Starting with Tesham. ओके ओके ओके. ततो वरार्हाः सुविशुद्धभावा तेषां स्त्रियस्तत् Bhavaha, भावाः. visarga is there. Then Tesham. ओके ओके. ततो वरार्हाः सुविशुद्धभावाः तेषां स्त्रियस्तत्र महानुभावाः. Priyeshu paneshu cha saptabhavaha. प्रियेषु पानेषु च सक्तभावाः. ददर्श तारा इव सुस्वभावाः. ददर्श तारा इव सुस्वभावाः. ततो वरार्हाः सुविशुद्धभावाः तेषां स्त्रियस्तत्र महानुभावाः. प्रियेषु पानेषु च सक्तभावाः ददर्श तारा इव सुस्वभावाः. ततो वरार्हासु विशुद्धभावाः तेषां स्त्रियस्तत्र महानुभावाः. प्रियेषु पानेषु च सक्तभावाः ददर्श तारा इव सुस्वभावाः. स्त्रियो ज्वलन्ती स्त्रपयोपगूढाः. स्त्रियो ज्वलन्ति स्त्रपयोपगूढा. गूढाः. Yes, Visarga. gudhaha. Yes, visarga. स्त्रियो Nishi- ज्वलन्ति. Hmm. It's not there in my book. Yes, in the previous line also it was not there. Visarga's Yeah. lopa happens, we have Yeah, to yeah. provide. ओके ओके. स्त्रियो ज्वलन्ति स्त्रपयोपगूढाः. निशीथकाले रमणोपगूढाः. निशीथकाले रमणोपगूढाः. ददर्श काश्चित् प्रमदोपगूढाः. ददर्श काश्चित् प्रमदोपगूढाः. यथा विहङ्गा विहगोपगूढाः. यथा विहङ्गा विहगोपगूढाः. The स्त्रियो visarga's ज्वलन्ति. lopa has happened because of some grammar rules. So when we break the sandhi and we chant, we have to provide the visarga. So we are breaking the sandhi and chanting. So in your book, it is not there, which is correct. But it is not that what is not correct we are chanting. It is we are breaking the sandhi. So as per the grammar rule, we are providing the visarga. So we won't remember later. You provide the visarga over there now only with the pencil and keep. स्त्रियो ज्वलन्ति स्त्रपयोपगूढाः. निशीथकाले रमणोपगूढाः. ददर्श काश्चित् प्रमदोपगूढाः. यथा विहङ्गा विहगोपगूढाः. स्त्रियो ज्वलन्ति स्त्रपयोपगूढाः. निशीथकाले रमणोपगूढाः. ददर्श काश्चित् प्रमदोपगूढाः. यथा विहङ्गा विहगोपगूढाः. Gudha and not to say da. Gudha no. Gudha. Mahaprana is there. Mark it and keep. Anya punarharmyatalopavishtah. अन्याः पुनर्हर्म्यतलोपविष्टाः. तत्र प्रियाङ्केषु सुखोपविष्टाः. तत्र प्रियाङ्केषु सुखोपविष्टाः. भर्तुः पराधर्मपरानिविष्टाः. भर्तृः परा धर्मपरा निविष्टाः. Say again. भर्तृः परा धर्मपरा Bhartru you are saying. It's not bhartru. Bhartuh. Tu. It's not true. Okay. It is tu. ओके. भर्तुः परा धर्मपरा निविष्टाः. ददर्श धीमान् मदनोपविष्टाः. ददर्श धीमान् मदनोपविष्टाः. अन्याः पुनर्हम्यतलोपविष्टाः. तत्र प्रियाङ्केषु सुखोपविष्टाः. भर्तुः परा धर्मपरा निविष्टाः. ददर्श धीमान् मदनोपविष्टाः. अन्याः पुनर्हर्म्यतलोपविष्टाः.
तत्र प्रियाङ्केषु सुखोपविष्टाः भर्तुः पराधर्मपरा निविष्टाः ददर्श धीमान् मदनोपविष्टाः अप्रावृताः काञ्चन राजिवर्णाः अप्रावृतः काञ्चनराजिवर्णाः काश्चित् परार्धास्तपनीयवर्णाः काश्चित् परार्ध्यास्तपनीयवर्णाः पुनश्च काश्चिच्छशलक्ष्मवर्णाः पुनश्च काश्चिच्छशल प्लीज रिपीट मैम पुनश्च पुनश्च काश्चिच्छशलक्ष्मवर्णाः अच्छा ओके पुनश्च काश्चिच्छशलक्ष्मवर्णाः कान्तप्रहीना रुचिराङ्गवर्णाः कान्तप्रहीणा रुचिराङ्गवर्णाः अप्रावृताः काञ्चनराजिवर्णाः काश्चित्परार्ध्यास्तपनीयवर्णाः पुनश्च काश्चिच्छलक्ष्मवर्णाः कान्तप्रहीणा रुचिराङ्गवर्णाः Good. अप्रावृताः काञ्चन राजिवर्णाः काश्चित् परार्धास्तपनीयवर्णाः पुनश्च काश्चिच्छशलक्ष्मवर्णाः कान्तप्रहीना रुचिराङ्गवर्णाः. Thank you, Lalitama. Nikhilaji, next 4 you can do. ततः प्रियान् प्राप्य मनोभिरामान् ततः प्रियान् प्राप्य मनोभिरामान् सुप्रीतियुक्ता सुमनोभिरामाः सुप्रीतियुक्ता सुमनोभिरामाः रामाः. सेकेंड लाइन ट्यून. गृहेषु हृष्टाः परमाभिरामाः. गृहेषु हृष्टाः परमाभिरामाः. That was for the second line. That was for the second line. Now the first line tune. गृहेषु हृष्टाः परमाभिरामाः. गृहेषु हृष्टाः परमाभिरामाः. हरिप्रवीरस्य ददर्श रामाः. हरिप्रवीरस्य ददर्श रामाः. I'm That is first line confusing. tune. ततः प्रियान् प्राप्य मनोभिरामान् सुप्रीतियुक्ता सुमनोभिरामाः गृहेषु हृष्टाः परमाभिरामाः हरि हरिप्रवीरस्य ददर्श रामाः. ततः प्रियान् प्राप्य मनोभिरामान् सुप्रीतियुक्ता सुमनोभिरामाः गृहेषु हृष्टाः परमाभिरामाः हरिप्रवीरस्य ददर्श रामाः चन्द्रप्रकाशाश्च हि वक्त्रमालाः चन्द्रप्रकाशाश्च हि वक्त्रमालाः वक्रासु पक्ष्माश्च सुनेत्रमालाः वक्रासु पक्ष्माश्च सुनेत्रमालाः ट्यून् ट्यून् विभूषणानां च ददर्शमालाः विभूषणानां च ददर्शमालाः शतहृदानामिव चारुमालाः. शतहृदानामिव चारुमाला. Okay, you chant the whole. You are getting when you are doing it whole. चन्द्रप्रकाशाश्च हि वक्त्रमालाः वक्रासु पक्ष्माश्च सुनेत्रमालाः विभूषणानां च ददर्शमालाः शतहृदानामिव चारुमालाः. चन्द्रप्रकाशाश्च हि वक्त्रमालाः वक्रासु पक्ष्माश्च सुनेत्रमालाः विभूषणानां च ददर्शमालाः शतहृदानामिव चारुमालाः नत्वेव सीतां परमाभिजाताम् पथि स्थिते राजकुले प्रजाताम्. प्रतिस्थिते राजकुले प्रजाताम्. No.
लतां प्रफुल्लामिव साधुजाताम् लतां प्रफुल्लामिव साधुजाताम् ददर्श तन्वीं मनसाभिजाताम् ददर्श तन्वीं मनसाभिजातां न त्वेव सीतां परमाभिजातां पतिस्थिते राजकुले प्रजातां लतां प्रफुल्लामिव साधुजातां ददर्श तन्वीं मनसाभिजाताम् Thank you, Nikhila ji. नत्वेव सीतां परमाभिजातां पथि स्थिते राजकुले प्रजातां लतां प्रफुल्लामिव साधुजातां ददर्श तन्वीं मनसाभिजातां राधा कृष्णन जी सनातने वर्त्मनि सन्निविष्टाम् सनातने वर्त्मिनि सन्निविष्टाम् मनी not mini रामे क्षणीं तां मदनाभिविष्टाम् रामे क्षणीं तां मदनाभिविष्टाम् ट्यून भर्तुर्मनः श्रीमदनुप्रविष्टाम् भर्तुर्मनः श्रीमदनुप्रविष्टाम् स्त्रीभ्यः पराभ्यश्च सदा विशिष्टाम् स्त्रीभ्यः पराभ्यश्च सदा विशिष्टाम् सनातने वर्त्मनि सन्निविष्टाम् रामे क्षणीं तां मदनाभिविष्टाम् भर्तुर्मनः श्रीमदनुप्रविष्टाम् स्त्रीभ्यः पराभ्यश्च सदा विशिष्टाम् सनातने वर्त्मनि सन्निविष्टाम् रामे क्षणीं तां मदनाभिविष्टाम् भर्तुर्मनः श्रीमदनुप्रविष्टाम् स्त्रीभ्यः पराभ्यश्च सदा विशिष्टाम् उष्णार्दितां सानुसुतास्रकण्ठीम् उष्णार्दिदां सानुसृताश्रकण्डीम् पुरावरार्होत्तमनिष्ककण्ठीम् पुरावरार्होत्तमनिष्ककण्डीम् सुजातपक्ष्मामभिरक्तकण्ठीम् सुजातपक्ष्मामभिरक्तकण्डीम् वने प्रनृत्तामिव नीलकण्ठीम् वने प्रनृत्तामिव नीलकण्डीम् उष्णार्दिदां सानुसृताश्रकण्डीम् पुरावरार्होत्तमनिष्ककण्डीम् सुजातपक्ष्मामभिरक्तकण्डीम् वने प्रनृत्तामिव नीलकण्डीम् उष्णार्दितां सानुसुतास्रकण्ठीम् पुरावरार्होत्तमनिष्ककण्ठीम् सुजातपक्ष्मामभिरक्तकण्ठीम् वने प्रनृत्तामिव नीलकण्ठीम् अव्यक्तरेखामिव चन्द्रलेखाम् अव्यक्तरेखामिव चन्द्रलेखाम् तां सुप्रदिग्धामिव हेमरेखाम् पां सुप्रदिग्धामिव हेमरेखाम् शतप्ररूढामिव वर्णरेखाम् शतप्ररूढामिव वर्णरेखाम् वायुप्रभुग्नामिव मेघरेखा वायुप्रभुग्नामिव मेघरेखाम् अव्यक्तरेखामिव चन्द्रलेखाम् पां सुप्रदिग्धामिव हेमरेखाम् क्षदप्ररूढामिव वर्णरेखाम् वायुप्रभुग्नामिव मेघरेखाम् अव्यक्तरेखामिव चन्द्रलेखाम् तां सुप्रदिग्धामिव हेमरेखाम् शतप्ररूढामिव वर्णरेखाम् वायुप्रभुग्नामिव मेघरेखाम् सीतामपश्यन्मनुजेश्वरस्य
रामस्य पत्नीं वदतां वरस्य रामस्य पत्नीं वरदां वरस्य वदतां not वरदा रामस्य पत्नीं वदतां वरस्य बभूव दुःखोपहतश्चिरस्य बभूव दुःखोपहतश्चिरस्य लवङ्गमो मन्द इवाचिरस्य प्लवङ्गमो मन्द इवाचिरस्य ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे पञ्चमः सर्गः सुन्दरकाण्डे पञ्चमः सर्गः हरि ओम् तत्सत् हरि ओम् तत्सत् सीतामपश्यन् मनुजेश्वरस्य सीतामपश्यन्मनुजेश्वरस्य रामस्य पत्नीं वदतां वरस्य बभूव दुःखोपहतश्चिरस्य प्लवङ्गमो मन्द प्लवङ्गमो मन्द इवाचिरस्य ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे पञ्चमः सर्गः हरि ओम् तत्सत् सीतामपश्यन् मनुजेश्वरस्य रामस्य पत्नीं वदतां वरस्य बभूव दुःखोपहतश्चिरस्य प्लवङ्गमो मन्दैवाचिरस्य ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे पञ्चमः सर्गः हरि ओम् तत्सत् ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्ति शान्ति शान्तिः हरिः ओम् श्रीगुरुभ्यो नमः हरिः ओम् श्री सीतारामचन्द्रार्पणमस्तु. This immense kripa, we could manage to do 2 chapters today. The second chapter being so long, we have borrowed a lot of time from Beli Gita. Hence, we will have to cancel the Ekanathi Bhagavad session because it will be 10:30 past in Singapore and then it will be 11 o'clock for them to finish. So we will not hold that session. We've affected, the ripple effect is there. But nevertheless, when we do something bigger, see the tune has changed to show the importance of the chapter. Hanumanji's feeling, he's seeing her, he's feeling sad seeing her. Please read the meaning, feel the gravity and enjoy the Sanskrit of it. How much prasa he has done, Valmiki ji's Sanskrit. That's why he is that Adi Kavi and means he's the greatest of all. From this chapter itself, he must have had the feel. But the ripple effect is there something great when we have to do something else we have to drop. All great things cannot be held together. Nevertheless, daily Gita has to go on. It's been going on for so many years. So we'll push into that. And those who have feel the class has been rushed, feel free to message me and I'll get it separately for you, whichever you've not understood those. Thank you for joining. Let's meet next Tuesday with renewed energy. Hari Om. Hari Om. Hari Om Varsha. Thank you. Thank you, my darling, for joining. See you next week. Hari Om. Thank you very much, Vashadi. Thank you, Ji. Hari Om.